चरणं शरणं गच्छामि। नवम्बर् मासाय मासिक पत्रम्। इदं P3Y मासिक पत्रस्य संस्कृतभाषायाम् अनुवादः अस्ति। P3Y शिक्षिका वा प्रेरका श्रीमती भारतीया महोदया तत्त्वावधाने कुर्वन् इदं मासिक पत्रम् 1 नवम्बर् 2025 तारिकात् 1 डिसेम्बर् 2025 तारिकापर्यन्तम् इदं सम्पूर्णमासं भवतः सर्वान् जनान् परमजीय शक्त्या महन्तः लाभाः लभ्यन्ताम्। पत्रस्य पूर्वाणि 8 वाक्यानि सन्ति। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करता हूँ, करती हूँ। 9वें वाक्यवत् परम जी अस्मिन् नवम्बर् मासस्य मासिक पत्रे स्वशक्तिं यच्छ। सम्प्रति इदं पत्रं कृत्वा अस्मिन् सम्पूर्णमासम् अतीव सुखकारी भवतु। अस्मिन् मासे भूयमाना सर्वासु P3Y विशेषकक्षासु अवश्यम् उपस्थिष्यामि। परम जी, अस्मिन् सम्पूर्णमासे मयि च मयि परिवारे वर्तमानात् अधिकतमं सुख शान्ति धन समृद्धि स्वास्थ्य निरोगिता सुरक्षा अभिवृद्धि च एधन्ताम्। परम जी, इदम् आगामी मासं मम व्यापार व जीविका हेतु अतीव सुखकारी भवतु। अतीव आय एधताम् अभिवृद्धि एधताम्। यथोचित प्रकारेण धनार्जनं करवाणि, उचित प्रकारेण व्ययं करवाणि, किञ्चित् धनं सञ्चयम् अपि करवाणि। अर्जित धनस्य किञ्चित् मात्र P3Y प्रचारे प्रसारे अपि व्ययं करवाणि। परिश्रमेण अर्जितं धनम् अपव्यये चिकित्सकस्य शुल्के व्ययं न भवतु। मां षष्टिवर्धने पशुपालने च P3Y कृत्वा भूरि लाभा भवन्तु। केनापि कारणेन भूतः ऋणात् शीघ्रं मुक्तं भवामि। निमज्जितं धनं शीघ्रं प्रत्यावर्तत। विपण्याः मन्द्याः प्रतियोगितायां जलवायोः केनापि दुष्प्रभावं मम व्यापारे जीविकोपार्जने न भवतु। एतत् हेतु प्रति रविवासरे प्रातः 11 भूयमाना लाइव ऑनलाइन व ऑफलाइन P3Y लक्ष्मी समृद्धि कक्षे अवश्यम् उपस्थितं भविष्यामि। अपि च गूगल मीटे भूयमाना P3Y लक्ष्मी समृद्धि अनुसंधान कक्षे उपस्थितं भूत्वा अहम् अतीव सुखिनः सम्पन्नः भवामि इति शक्तिं मां प्रयच्छ। परम जी, पितॄणाम् आशीर्वादः अनुकूलता च परिवारे भवन्तु। प्रतिबन्धित कार्याणि शीघ्रं पूर्णं भवन्तु। पितरः तृप्तं भूत्वा वंशजनानाम् आशीर्वादं यच्छत्। अपि च केनापि प्रकारस्य भाग्यदोषात् परिस्थितिदोषात् कुदृष्टिप्रभावात् मायाविशक्तिप्रभावात् विरोधिनां कुप्रभावात् ग्रहदोषात् वास्तुदोषात् कालसर्पदोषात् निवारणार्थं सजीव अमावस्या कक्षां 19 नवंबर 2025 तारिखे अवश्यम् उपस्थिष्यामि। अधिकतमं लाभार्थं यथासम्भव स्वगृहे P3Y अमावस्या गूगल मीट कक्षाम् आयोजनम् अपि करिष्यामि। परम जी, P3Y कृत्वा अहम् अतीव आत्मविश्वासी भवामि, स्थिरबुद्धि भवामि। बहवः P3Y प्रचारं कृत्वा मम वाचन क्षमता एधै। परम जी, मह्यं शब्दानि यच्छ, वाणीं यच्छ, मनोबलं यच्छ, येन अहम् अज्ञातेषु जनेषु अपि P3Y निमन्त्रणपत्रेण P3Y गुड्लक् कार्डेन P3Y विद्यया भूरिः प्रचारं कर्तुं शक्नोमि। स्वबृहद् इच्छापूर्तिशक्तिं लब्धुं शक्नोमि। परम जी, मया प्रशिक्षितानां जनानाम् अपि बहवः कार्याः सिद्धाः भवन्तु, येन परमजीः पराशक्ति यशं सम्मानम् एधेतां मम अपि मानम् एधै। अधिकतमं जनान् P3Y वेलफेयर फाउंडेशन यूट्यूब चैनल माध्यमेन P3Y NCR इंडिया फेसबुक माध्यमेन च प्रतिदिनं प्रातः 11 सायं 7 च भूयमाना इलेक्ट्रॉनिक माध्यमेन कक्षाया सूचनाम् अपि दास्यामि वा चैनलम् अनुसरणं कर्तुं हेतु प्रोत्साहितं करिष्यामि। परम जी, मम विद्यार्थी जीवनं तथा मम संतानानां जीवनवृत्ति भूरि सफलाः सिद्धाः भवन्तु।
नियमित P3Y कृत्वा अहम् अतीव आत्मविश्वासी भवामि। अध्यापकानां मित्राणां च अधिकतमं सहयोगं लभै। अध्ययने अतीव परिश्रमं करवाणि। प्रतिदिनं विद्यार्थिनिवेदनं पठामि च। इदं सत्रम् अतीव सुखकार्यं सफलं सिद्धं च भवतु। P3Y मासिकपत्रिका दिनदर्शिकानुसारे अस्मिन् मासे भूयमाना सर्वाः P3Y कुशलविद्यार्थिकक्षासु अनुसन्धानकक्षासु उपस्थितं भूत्वा स्वशक्तिं पुनर्सञ्चालितं करिष्यामि। P3Y मासिकसमाचारपत्रिकानुसार परमजीवचनेन महाभारत्याः सन्देशेन P3Y कर्तानां सुखद अनुभवेन च पाठकानां मनोबलम् आत्मविश्वासं च एधन्ति। इदं पत्रिकां गृहे कार्यालये आपणे सङ्ग्रहकक्षे स्थापयन् सकारात्मकता सुरक्षा च वर्धयति। अस्मिन् पत्रिके आगामिमासे भूयमाना सर्वाः P3Y कक्षानां सूचना सर्वाः P3Y साहित्यानां सूचना पाठकानां सुविधानुसार वर्तते। इदं पत्रिका P3Y प्रचारस्य सुन्दरं माध्यमम् अपि अस्ति। इदं P3Y पत्रिकामाध्यमेन प्रचारं कृत्वा मनः विचारः शान्तं भवतः सकारात्मकता अपि एधन्ति। एतत् हेतु इदं पत्रिकां स्वयमपि पठनीयम्, अन्यान् जनान् अपि एतत् पठनाय प्रेरितं करणीयम्। नवम्बर् मासे भूयमाना सर्वाः उत्सवाः P3Y कृत्वा अतीव सुखकारी भवन्तु। अस्मिन् मासे देवप्रबोधिनी एकादशी कक्षे, P3Y स्नानपूर्णिमा देवदीपावली कक्षे, P3Y आवला नवमी तुलसी विवाह विशिष्ट कक्षे, मासिक शिवरात्रि कक्षे अवश्यं च उपस्थितं भविष्यामि। 2025 अक्टोबर् मासस्य सर्वान् सुखद अनुभवान् धरोहर दैनिक्यां पुस्तके लेखिष्यामि। P3Y अनुभवान् दृश्य अथवा श्रवण माध्यमेन समूहे प्रसारितं कृत्वा प्रचारशक्तिं लब्धिष्यामि। परमजी भवतः कृपया अक्टोबर् मासम् अतीव सुखकारी अभवम् इत्यर्थे धन्यवाद परमजी, धन्यवाद परमजी, धन्यवाद परमजी। परमजी नियमित P3Y कृत्वा एतत् नवम्बर् मासम् अपि पूर्वमासेनापि अधिकतमं सुखकारी भवतु। इदं मम इच्छां पूरयत्। दशमे वाक्यवद् इच्छा पूर्णमा न भविता एव पकरे भेंट राशि यस्मिन् अपि भवान् अर्जनं करोति स्वयं निर्धारितं कुरु। परमज्यै दास्यामि। एकमात्रकः जलम् अर्पणं करिष्यामि, पुष्पम् अर्पणं करिष्यामि। एकादशवाक्यवद् इच्छा पूर्णमा न भविता एव पकरे एतस्मिन् मासे एकादश नवीनानां जनानां केनापि माध्यमेन P3Y प्रशिक्षयामि। चरणं शरणं गच्छामि।